विषयः ग्रन्थलिपि तालपत्रविषये प्रस्तोत डाक्टर् कृष्णमाचारी पाण्डिचेरीतः अत्र उपोद्घातः तालपत्राणां विषये सुविस्तृतत्वेन क्रियते अनन्तरं तत्र उपयुज्यमानाः लिपयः परिचायन्ते तालपत्राणां चयनविषयेपि प्रस्तूयते अनन्तरं ग्रन्थानां विषये तत्र अन्वेषणकार्यविषये च प्रस्तावः तदनु मातृकाणां सङ्ग्रहविषये अनन्तरं तासाम् अनुक्रमणिकाकरणविषये च प्रस्तूयते अनन्तरं तालपत्रकोशानां पालनं कथं भवेत् इत्युच्यते अनन्तरं लिप्यन्तरेषु लेखनविषये प्रस्तावः तदनु कोशपठनं अथवा मातृकापठनं परिचायते अनन्तरं तालपत्रेषु लेखनसामग्री मसि इत्यादीनां विषये प्रस्तावः अनन्तरं तालपत्रकोशानां रक्षणं कथं भवेदिति विव्रियते पाठभेदानां पुस्तकप्रकाशनविषये च अनन्तरम् उच्यते अन्ते उपसंहारः क्रियते ॐ नमो ब्रह्मणे श्रीगुरुभ्यो नमः प्रमोदास्पदं भवति यद् वयं सर्वे भारतीयाः अस्माकं जननी आर्यावर्ताख्या पुण्यभूमिः अस्मद्देशाद् ऋते नान्यस्य देशस्य पुण्यभूम्यभिख्या भगवतः विष्णोः रामरूपस्य कृष्णरूपस्य त्रिविक्रमरूपस्य पादस्पर्शः सर्वत्र कृतोस्ति देवतात्मा हिमालयोस्ति गंगा यमुना सरस्वत्याद्याः वेदपुराण इतिहासप्रसिद्धाः पुण्याः नद्यश्च प्रवहन्ति सम्पूर्णोऽपि भारतदेशः शिवविष्णोद्यालयावृतो अस्ति अतः दैवतस्य सर्वत्र सान्निध्यं येभिः बहुभिः हेतुभिः अस्माकम् आर्यावर्ताख्यो देशः पुण्यभूमित्वं भजते अन्योऽस्माकं प्रमोदविधायी हेतुः अस्ति यश्च अस्माकं चतुर्णां वेदानां स्वामित्वं नान्येषां देशानाम् इत्यमुं विषयं सगर्वं प्रकटीकरणे दृढा अस्ति अस्माकं मतिः तादृशाः वेदाश्च श्रुतयः इति नामधेयान्तरेण श्रुतिमधुरास्सन्तः श्रूयन्ते कर्णाभ्याम् इति श्रुतयः इति व्युत्पत्त्या यदा अस्माकं श्रवणेन्द्रिये मधुपूर्णे कुर्वन्ति सदा अस्माकं श्रवणेन्द्रिये मधुपूर्णे कुर्वन्ति धर्मार्थं भगवतो जनार्दनात् आविर्भूतस्य वेदस्य श्रुतिमात्रगोचरत्वात् लेखनस्य आवश्यकता नैव जाता भगवान् विधात्रे ब्रह्मणे प्रथमं वेदान् उपादिशत् ततो मन्त्रद्रष्टारो ऋषयः परम्परया सम्पूर्णे भारते वेदान् प्रचारयामासुरिति विश्वसिमः इत्थं श्रवणेन्द्रियमात्रेणैव प्रचारस्य प्राप्तत्वात् लेखनस्य अनावश्यकत्वाच्च वेदानां प्राशस्त्यं शक्यते ज्ञातुम् एतादृशः क्रमः अथवा एतादृशी पद्धतिः यस्मिन् कस्मिन्नपि देशान्तरे नास्तीत्यन्यदेतत् प्रमोदस्थानम् इत्यत्र नास्ति कश्चन संशीतिलेशः किञ्च प्रमोदसोपानानि बहूनि वर्तन्ते अस्माकं देशस्य अन्यदेकं सोपानं भवति इति इतिहासाख्यम् इतिहासश्च श्रीमद्रामायण श्रीमन्महाभारते अनयोरुभयोः इतिहास इत्यभिख्या इति इह आस इति पदैरेव ज्ञायते यत् रामचरितं कृष्णचरितं वा भारते वृत्तं तस्य इतिहास इति नाम आदिकविकृत आदिकाव्याख्य रामायणं वसुधाश्रोत्रजेन वाल्मीकिना चतुर्विंशतिसहस्रसङ्ख्यायां कृतं रचितं लिखितमिति प्रथा वर्तते परं कस्मिन् कया सामग्र्या लिखितमित्यादि विषयाः नोट्टङ्किताः सन्ति ये च नावश्यकाः परन्तु श्रीमन्महाभारतस्य स्थितिः तादृशी नासीत् तस्य लेखयिता भगवान् व्यासः आसीत् लेखकश्च श्रीविनायकः इत्यमुं विषयं दृढयितुं सत्यापयितुम् एकदन्तः इति पदं केवलम् अलं भवति समर्थं भवति शक्तं भवति अत्र विषये लेखनसामग्री उक्ता लेखनस्य आधारभूतं तालीपत्रं च उक्तं दर्शितं च चित्रेषु तृणमपि च भवत्यायुधं वल्लभानां
इति रीत्या भगवतः विनायकस्य सर्वसामर्थ्यम् एवं भगवतः व्यासस्य असाधारणी दैवी शक्तिश्च निरूपयितुं युक्ता। प्रकृतसङ्गतोऽयं विषयः यः पुराकाले आत्मपरमात्मसम्बन्धिनः सर्वे विषयाः तालपत्रे एव लिखिताः इत्यमुं निर्धारयन्ति। पूर्वोक्तस्य विषयस्य उपोद्बलकतया महाकवेः कविचक्रवर्तिनः कालिदासस्य कश्चन श्लोकोऽस्ति यश्च सर्वविपश्चिद्विदितः। स च श्लोकः कात्वं बाले काञ्चनमाला कस्याः पुत्री कनकलतायाः हस्ते किन्ते तालीपत्रं का वा रेखा का का गागा इति कन्यामुद्दिश्य प्रश्नस्य कृतत्वात् कन्या के छन्दसि प्रश्नोत्तरप्रणालीयुक्तः आनन्दावहः श्लोकः अवश्यं निर्देष्टव्योऽस्ति। श्लोकोऽयं प्राचीने काले सर्वे विषयाः तालपत्रेषु लिखिताः इति विषयं निरूपयितुम् उपोद्बलकतया वरीवर्ति। श्लोकस्य अर्थः स्पष्ट एव अपि तु श्लोके वर्तमानम् एकं मुख्यं पदम् अवधानार्हं भवति, तच्च पदं तालीपत्रमिति। जटा मला जटा ताली शिवासा मलकीति च तालः करतलेऽङ्गुष्ठमध्यमाभ्यां च संवितं गीतकालक्रियामाने करस्पाले द्रुमान्तरे वाद्यभाण्डे च कांसस्य सरौ ताली जटौषधौ क्लीबं तु हरिताले च इति अमरकोशमेदनीकोशौ। कोशानुसारं तालीपत्रप्रयोगः कृतो वर्तते तालपत्रसमाने अर्थे। तालपत्रकोशः मातृका इत्यादीनि नामान्तराण्यपि व्यवहारे दृश्यन्ते। तलप्रतिष्ठायाम् इत्यस्मात् धातोः निष्पन्नोऽयं तालशब्दः। सङ्गीतशास्त्रसम्बद्धस्य तालशब्दस्यापि एवमेव निष्पत्तिः। तालपत्रोपरि वर्तमानेषु तालपत्रेषु वायोः आघातेन कश्चन शब्दो जायेत, स च शब्दः तालतुल्यम् इति कृत्वा स वृक्षः तालवृक्ष इति पुंसि ताली इति स्त्रिया व्यवहारः। एतादृशस्तालवृक्षः सिकतिले उष्णप्रदेशेषु भूसारमात्रं सञ्चोष्ये प्ररोहति। तालपत्रेण क्रियमाणं व्यजनं वातपित्तश्लेष्मादिदोषान् निरस्यति इति वैद्यशास्त्रप्रसिद्धिः। अनेन तालपत्रस्य रोगनिवारकत्वरूपो गुणः अस्ति इति सिद्धम्। सामान्यतः एव पत्राणां स्वाभाविकं शुद्धत्वं ज्ञातं वर्तते। तद्यथा आम्रनिम्मादिपत्राणि गृहद्वारेषु शुभकर्मसु च अलङ्काराद्यर्थम् उपयुज्यन्ते, तानि नैव क्षाल्यन्ते, क्षालनस्य आवश्यकतापि नास्ति। तथा वर्तमानानि तानि साङ्क्रामिकान् दोषान् निवारयन्ति। पुराकाले हिङ्गुकर्पूरादिपत्राणि पलाशादिपत्रेष्वेव स्थाप्यमानानि शुद्धानि इति परिगण्यमानानि आसन्। पत्रव्यवहारपात्रभूतं पत्रं यच्च काकिदमित्यद्यत्वे व्यवह्रियते तस्यापि स्पर्शः पूर्वतनैः न कृतः आसीत्। एतादृशैः बहुभिः कारणैः तालपत्रे लेखनं सर्वैः क्रियमाणम् आसीत्। पत्रस्य दैर्घ्यं नैबिड्यं च लेखनाय अनुकूलम् आसीत् इत्यादीनि बहूनि निदानानि। द्राविडीति प्रसिद्धतमिल्भाषया सह सम्बन्धिनः सर्वे काव्यनाटकादिग्रन्थाः तालपत्रेष्वेव लिख्यमानास्सन्तः सहस्रसंवत्सरपर्यन्तमपि स्थिरं तिष्ठन्तीत्येतन्महदाश्चर्यं। सत्यमेतत् विविधेभ्यः देशान्तरेभ्यः आगच्छन्तो यात्रिकाः अपि ग्रन्थालयेषु एतादृशान् तालपत्रकोशान् दृष्ट्वा आश्चर्यचकिताः भवन्ति। अयम् अनुभूतपूर्वो विषयः। औवयारिति या तमिल् कवयित्री आसीत् सा बहुषु भिन्नभिन्नविषयेषु काव्यानि कृतवती। तेषु ग्रन्थेषु कीदृशाः पुष्पवृक्षकाः गृहोद्यानेषु प्ररोपणीयाः इति विषये, शतं पुष्पवृक्षकाः गृहारामेषु प्ररोपणीयाः इति शीर्षके कश्चन ग्रन्थः रचितः। बहुः कालात् परं स ग्रन्थः महामहोपाध्यायेत्यादि बिरुदबाजः ऊवे स्वामिनाथय्यर्हस्ते लब्धः। स च तम् अपूर्वं ग्रन्थं दृष्ट्वा मुद्रापयितुकामः अभवत्। यदा स उद्घाटितवान् तदा तस्मिन् पुस्तके सप्तोत्तरनवतिपुष्पवृक्षकाणां कृते एव पत्राणि आसन्। तेन खिन्नः स्वामिनाथवर्यः तमेव विषयं सदा चिन्तयन् आसीत्। किञ्चित् कालानन्तरं कुम्भकोणक्षेत्रे स्नातुं कावेरीं गतः आसीत्।
तदा एव काचन वृद्धा कतिपयानि अनावश्यकानि इति मत्वा तेषां मूल्यं महत्वं च अजानाना जले अपातयत् तानि सर्वाण्यपि पत्राणि स्वामिनाथवर्यस्य हस्ते लब्धानि दृष्टानि च अहो तस्य कियान् प्रमोदः निरवधिकः खलु तस्य प्रमोदः विसृष्टानां पुण्यपुष्पवृक्षकाणां लाभेन सुतरां हृष्टः स्वामिनाथवर्यः तं प्रकाशयामासेति विदुषां वार्ता किञ्च तिरुकुरल् इति लोकप्रसिद्धस्य सर्वभाषानुवादं प्राप्तस्य वेदोपमं मन्यमानस्य ग्रन्थस्य कर्तुः तिरुवळ्ळुवर् हस्ते च तालपत्रपुस्तकं लेखनसामग्री च दृष्टिगोचरे स्याताम् द्विसहस्रवर्षेभ्यः प्राक् स आसीदति तदात्वे च सर्वे विषयाः तालपत्रे लिख्यमानाः आसन् इत्यादयो विषयाः तिरुवळ्ळुवर् सकाशात् ज्ञातुं शक्यन्ते व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे वीणा पुस्तकहस्ताम् इत्यादि ध्यानश्लोकमुखाच्च तालपत्रलेखनं तालपत्रमयकोशः अथवा पुस्तकम् एतत् सर्वम् अत्यन्तं प्राचीनम् इत्यमुं निरूपयति तालाङ्कस्य तथाविधा विहृतयः इति श्रीनिगमान्तमहादेशिकाचार्याः श्रीकृष्णस्य ज्येष्ठभ्रातरं बलरामं तालाङ्कशब्देन निर्दिशन्ति तालवृक्ष एव बलरामस्य ध्वजः इत्यनेन तालवृक्षस्य पावनत्वं बहुगुणत्वं च द्योत्यते अस्मात् प्रत्येकस्मिन्नपि तालपत्रे दैवसान्निध्यं सिद्धम् इत्येतन्निश्चर्चम् अव्वयार्नाम्नि वृद्धा कवयित्री कदाचित् अलब्धविद्यस्य अथवा अकृतविद्यस्य गर्हणीयां स्थितिम् एवं वर्णयति अवैनडुवे नीट्टोलै वासियानिन्द्रान् इति अकृतविद्यः कश्चित् कस्मिंश्चत् सदसि तालपत्रे वर्तमानम् एकमपि पत्रं वाचयितुम् अथवा पठितुं न प्रभवति इति कवितायाः अर्थः अवैनडुवे सभामध्ये नीट्टोलै दीर्घतलं तालपत्रम् इत्येव कवयित्र्या प्रयुक्तं महान्तं ग्रन्थम् इति तु न प्रयुक्तं दीर्घतलं तालपत्रं पठितुम् अकृतविद्यः न शक्तः इत्येव उक्तम् एतत् सर्वं किमर्थम् इति चेत् सर्वोऽपि विषयजातः पुराकाले तालपत्रेष्वेव अलिख्यत इति दृढयितुमेव देवाराख्यतमिल्गाथायाः कर्तृषु अन्यतमसुन्दरमूर्तिस्वामी काञ्चन कन्याम् ओढुम् ऐच्छत् तदा शिवः तत्र आगत्य तव मम च कश्चन व्यवहारो वर्तते तस्य उत्तरं कथयित्वा ततः पश्चात् विवाहितो भव इत्युक्तवान् कीदृशः व्यवहारः इति सुन्दरमूर्तिस्वामिना पृष्टे भगवान् शिवः सर्वमस्मिन् तालपत्रे वर्तते इति किञ्चन तालपत्रं दर्शयित्वा अस्मत्समयानुसारम् अथवा अस्मत्शपथानुसारं त्वं मम दासोऽसि त्वद्दास्यम् अस्मिन् पत्रे निरूपितं वर्तते लिखितं वर्तते इति अयमपि शिवसुन्दरमूर्तिस्वामिनोः वृत्तान्तः पुराकाले तालपत्रलेखनमेव शरणम् इति दृढयितुं शक्तः किञ्च नगरत्तार् कलैक्कळञ्जियम् इति शीर्षके मणिवाचकप्रचुरकर्तृभिः प्रकाशिते कस्मिंश्चित् पुस्तके रामायणपठनम् इति शीर्षके तालपत्रविषये समीचीनः सन्तोष्टव्यश्च कश्चन विषयः उट्टङ्कितो दृष्टः नगरत्तार् रामायणं पठितवन्तः के ते नगरत्तार् इति पृष्टे नगरे भवाः नागरिकाः इतिवत् नगरत्तार् इत्ययं शब्दः अगस्त्यभाषायां तमिल्भाषायां कस्मिंश्चित् विशिष्टे पारिभाषिके अर्थे उपयुक्तो दृश्यते नगरत्तार् नाम कश्चन जनसमूहविशेषः तेषु विशिष्टाः गुणाः आचारानुष्ठादीनि च आसन्निति ते नगरत्तार् इति ख्यातिं प्राप्ताः तादृशास्ते चेट्टिनाडुनगरजनाः रामायणकथां गद्यरूपेण मध्ये मध्ये ग्राम्यगीतैः सह कम्बरामायणगाथाः तालपत्रेषु विलिख्य भक्तिभावनया तानि तालपत्राणि संरक्ष्यमाणाः आसन् प्रत्यब्धं च नभोमासे अथवा कन्यामासे सङ्गीभूते सदसि केनापि अध्यापकेन अथवा मुख्यतरग्राम्यजनेन रामायणकथा पठ्येत एवं प्रथमदिनात् प्रभृति त्रिंशद्दिनपर्यन्तरामकथापठनं व्यवहारे आसीत्
भक्तिश्रद्धापूर्वक पठता कुटुंबा सन्तानर्दि सर्वाभीष्ट सिद्धिश्च भवन्ति तेषां आसीत् दृढ़ो विश्वास। कालानुसारं च तालपत्रग्रन्थाः कार्पासिकपत्रेषु अथवा काकिदपत्रेषु हस्तलेखनरूपेण आहोस्वित् पुस्तकरूपेण वा परिवर्तिताः सन्ति अद्यत्वे। तथापि पुस्तकरूपेण परिणतिं गतस्य अस्य पत्रस्य अथवा पुस्तकस्य येडु इत्येव व्यवहारः। यथा मृदा निर्मितः घटः लोहान्तरेण कृतः सन्नपि घटः पाणै इत्यभिख्यां न जहाति। किञ्च ताली इत्येतत्पदं तालीपत्रार्थकं सदपि मांगल्यसूत्रेण सह हेममयं सौभाग्यसिन्नं चत् सौभाग्यसिन्नं सत् तदपि ताली इत्येव प्रसिद्धिं लभते तमिल भाषायां। किञ्च ते नगरतार्जनाः पूजासामग्रीनिक्षेपमञ्जूषां यथा भक्त्यतिशयेन आदरं प्रकटीकुर्युः तथैव येडु इत्यभिख्यां प्राप्तं रामायणमपि भक्त्यादरैः परिपालयन्ति परिपालयेयुर्वा। महाभारत आयुर्वेद ज्योतिषस्मृत्यादयः सर्वेपि ग्रन्थाः ऋषिभिरेव सत्यवचोभिरेव तालपत्रेषु लिखिताः। कृष्णदेवरायनाम्ना भूपालेन भगवते श्रीनिवासाय समर्पितेषु बहुषु वस्तुजातेषु तालपत्रकोशाः अपि अन्यतमाः इति विश्वसनीया अद्यतना अभिनवा वार्ता। वर्मकलासम्बन्धिनः अनेके तालपत्रकोशाः केरलेषु उपलभ्यन्ते इत्यपि अभिनवा वार्ता। तालपत्राणि स्वतःशुद्धानि आचारार्हाणि इति कृत्वा सर्वान् विषयान् तालपत्रेषु लिखितवन्तः। तादृशाः महापुरुषाः उत्तमपुरुषाः अस्माकं पूर्वजाः व्यवहारे वर्तमानं कार्पासाख्य काकिदापरपर्यायं पत्रं मनसापि न स्पृशेयुः। अयमेव मुख्यो हेतुः तालपत्रेषु लेखनस्य। लिपयः भगवान् पाणिनिः इन्द्रवरुण भवशर्वरुद्रमृडमृडा हिमारण्य यवयवन मातुलाचार्याणाम् आनुक् इति दीर्घतरे सूत्रे यवनानां लिपिः यवनानि इत्यानुगागमसहितरूपसिद्धये पठितवान्। तस्याः लिपेः तालपत्रेण सह सम्पर्कः भवति वा न वा न जाने। केरली द्राविडी कर्णाटकी आन्ध्री उत्कली नन्दिनागरी प्रभृतयो बह्व्यो लिपयः भारतदेशे वर्तन्ते। सहैव ग्रन्थलिपिः व्यवहारे महान्तम् उपकारं कुर्वाणा तालपत्रादि अधिरूढा तालपत्रमेव आत्मनः प्रधान आसस्थानमिति कथयन्तीव उपकारः उपकरोत्यस्माकं। भारते वर्तमानाः सर्वा अपि लिपयः संस्कृतभाषायां स्वस्वलिप्यामेव लिखितुं शक्ताः सन्ति। द्राविडीम् अथवा तमिलभाषां विहाय तमिलभाषायाम् उच्चारणानुसारम् उच्चारणसौकर्यानुसारं च अधिकाक्षराणि न सन्ति। सन्दर्भानुसारम् एकमेव अक्षरं कदाचित् पकारत्वेन कदाचिच्च बकारत्वेन यथा कन्दुकपर्यायः पन्दु इति बन्धुपर्यायः बन्धु इति च। एतादृशीं विकटां परिस्थितिं दूरीकर्तुं ग्रन्थलिपिम् उपायुञ्जन् अस्मत्पूर्वजाः। अयञ्च ग्रन्थशब्दः ग्रन्थबन्धने इत्यस्मात् धातोर्निष्पन्नः। अन्याभिः सर्वाभिः लिपिभिः बन्धं सम्बन्धं सुलभया रीत्या लभते इति कृत्वा अस्याः लिपेः ग्रन्थलिपित्वं। ग्रन्थलिप्यां वेदेतिहासपुराणनाटकाव्याद्यनेके विषयाः लिख्यमानाः सन्तः। मुद्रणसौकर्यप्राप्त्यनन्तरञ्च मुद्रिता अभवन्। तालपत्रेषु ग्रन्थलिप्यां लेखनम् अयश्शलाकया लेखनं सौकर्याय भवति। नागरीलिपिः तालपत्रोपि लेखनस्य तथा अनुकूला न भवति। अक्षराणां शिरसि लेखानां निक्षेपेण पत्राणि विदारितानि भवेयुः। अतः नागरीलिप्यां तालपत्रकोशाः विरलाः एव। केरल्यादिलिपिः उपयुज्य वेद इतिहासपुराणनाटकाद्यनेके विषयाः तालपत्रेषु लिख्यमानाः आसन्निति तु विषयो ज्ञातपूर्व एव। तुलु अथवा तिगलारीलिप्यां लिखिताः तालपत्रकोशाः बहवः सन्ति। वैद्येश्वरन् कोयिल् इति क्षेत्रपरिसरे बहवः नाडीज्यौतिषिकाः तालपत्रमयकोशान् स्वस्वहस्ते धरन्तः अद्याप्य आगन्तूनां भविष्यत्कालजिज्ञासूनां फलानि कथयन्तः सन्ति।
इत्थमेव उक्तासु सर्वासु लिपिषु तालपत्रकोशाः वर्तमानाः सन्तः अस्मद्देश बहुविध समृद्धिषु इमे कोशाः अपि समृद्धिभाक्त्वं भजन्ते। अद्यत्वे ओरिस्सा इति पूर्वस्मिन् काले उत्कल इति प्रसिद्धे प्रदेशे बन्धनकाव्यनाम्नि तालपत्रकोशाः वर्तन्ते, येषु चित्राणि रताद्याकाराणि रचयित्वा तेषु कोष्ठानि च कृत्वा प्रतिकोष्ठं श्लोकानाम् अक्षरं लिखितं यद् अत्यन्तं द्रष्टॄन् आवर्जयति। तालपत्राणां चयनं सिकतिलप्रदेशेषु प्ररूढानां तालवृक्षाणां पत्राणि दृढानि अथवा निबिडानि दीर्घानि च भवन्ति। एतादृशानि पत्राणि आनीय अथवा आनाय्य पक्वानि कृत्वा सर्वाण्यपि पत्राणि यथा दैर्घ्ये परिणाहे अथवा विशालतायां च समानि स्युः तथा करणम् आवश्यकं। पक्वानां पक्वकरणं नाम नात्युष्णत्वं नातिशीतत्वं च, यथा तानि प्राप्नुयुः तथा। यदा पत्राणि स्फुटितानि न भवेयुः तदा तानि पक्वपत्राणि लेखनार्हाणि भवन्ति। तालपत्राणां दैर्घ्यं 30 अङ्गुलं यावत् तथा परिणाहश्च 2.5 अङ्गुलं जायसापक्षेण स्यात्। समीकृतानां तालपत्राणां वामदक्षिणपार्श्वयोरुभयोरपि विशिष्टेन तीक्ष्णेन आयुधेन रन्ध्रकरणं रज्जुद्वारा तालपत्रकोशं बद्धुम् अनुकूलं भवति। सहैव तालपत्रपरिमाणादपि ईषदधिकदैर्घ्यवैशाल्ययुक्ते काष्ठद्वये रन्ध्रेण सह सम्पादनीये। ये काष्ठे काष्ठान्तर्गतानि तालपत्राणि सुखं चिरं रक्षेतां। ग्रन्थाः इत्युपशीर्षके केचन विषयाः उच्यन्ते पठ्यन्ते वा? ग्रन्थाः मुद्रितग्रन्थाः, तादृशाः मुद्रितग्रन्थाः अस्मासु पुस्तकापणेषु ग्रन्थालयेषु विद्यालयेषु कलाशालासु इति सर्वत्र वाविद्यन्ते। ते च ग्रन्थाः अस्माभिः कथं प्राप्ताः इति प्रश्ने पृष्टे हस्तलिखिततालपत्रकोशेभ्यः इत्युत्तरं सिद्धं वर्तेत। तालपत्रकोशानां मातृकाः इत्यपरं नाम मातृस्थाने भूत्वा सर्वान् ग्रन्थान् उत्पादयति। ग्रन्थानाम् उत्पादने मातृकाः हेतवो भवन्ति। हस्तलिखिततालपत्रकोशाख्य अपरपर्यायाः मातृकायाः एव सर्वेषां ग्रन्थानाम् आविर्भावः। अतः हस्तलिखिततालपत्रकोशानां मातृका नाम मातृका इति नाम युक्ततरमेवेति भाति। तथैव तन्नाम्नैव बहवो विद्वद्वरेण्याः उपयुञ्जते। एकैकोऽपि ग्रन्थः अथवा एकैकमपि पुस्तकम् अनेकेषां हस्तलिखिततालपत्रकोशानां साह्येन सम्पाद्यते। कनीसापक्षेण 7 तालपत्रकोशानाम् आधारपूर्वकमेव पुस्तकसम्पादनं सुकरं भवति। उदाहरणार्थम् आपस्तम्भधर्मसूत्रस्य सम्पादयितारौ आ चिन्नस्वामिशास्त्री आ रामनाथशास्त्री च कथयतः यत् 8 आदर्शपुस्तकानां साह्येन सम्पादितमिति। ते च आदर्शग्रन्थाः सहायकग्रन्थाः कुम्भकोणे नागराक्षरेषु मुद्रितं मदीयं पुस्तकं, मुम्बय्यां डाक्टर् बूलर् महाशयेन मुद्रितं विश्वविद्यालयीयं पुस्तकं द्वितीयम्। अस्मन्मातुलगृहादानीतं ग्रन्थाक्षरैः तालपत्रेषु लिखितं तृतीयं। पण्डितप्रवरश्री विद्याधरशर्ममहोदयानां हस्तलिखितं पुस्तकं चतुर्थं। मैसूरुपुरे देवनागराद्य अक्षरेषु मुद्रितं सरस्वतीभवनाल्लब्धं पुस्तकं पञ्चमं। महीशूरपुरे एवं तैलङ्गाक्षरेषु मुद्रितं 6। दक्षिणदेशस्थसुन्दरगिरिसमारब्धसमाख्यग्रामवास्तव्यानां श्रीमतां पण्डितकल्याणसुन्दरशास्त्रिणां ग्रन्थाक्षरैः तालपत्रेषु लिखितं 7। श्रीमताम् आचार्यध्रुवमहोदयानां पुस्तकम् आङ्ग्लभाषानुवादरूपम् 8। निम्नोक्त उदाहरणेन ज्ञायते यत् प्रथमतया पुस्तकसम्पादनं संस्करणं वा अत्यन्तं श्रमसाध्यं कष्टभूयिष्टं च। तदर्थं तत्सम्बन्धिनः तालपत्रकोशाः आवश्यकाः। ते कुत्र वर्तेरन् कुत्र लभ्येरन् इति ज्ञानम् आवश्यकं। तदर्थम् अद्यत्वे
अनुक्रमणिकाः सर्वेषु मुख्येषु समालोचनकेन्द्रेषु प्रकाशितास्सन्ति ताः अनुक्रमणिकाः तालपत्रलाभाय अवश्यम् उपकुर्युः विद्वज्जनपरिचितजनसहायेनापि तादृशाः कोशाः कुत्र लभ्यरन् इति ज्ञातुं शक्यते साम्प्रतं तु नवनवानि यन्त्राणि आविष्कृतानि बहूपकारे सिद्धानि प्रसिद्धानि च वर्तन्ते एतेषाम् आविष्करणात् पूर्वं ग्रन्थसम्पादनं तथा सुलभं न भवति यथा अद्यत्वे हस्तलिखिततालपत्रकोशानाम् उपलब्धये सम्पादकेन तत्र तत्र गन्तव्यमेव आसीत् कालव्ययधनव्ययादि बहुव्ययसमूहं ते प्रत्यक्षीकृतवन्तः तथा जायमानान् कष्टजातान् तृणीकृत्य महताश्रमेण ते सम्पादयन्ति स्म ग्रन्थान् अतः तैः सम्पादितानां ग्रन्थानां महान् आदरो देयो भवति विद्वानैव विजानाति विद्वज्जनपरिश्रममिति रीत्या सम्पादितेषु पुस्तकेषु गुणाः उद्घोषितव्याः दोषास्तु न तथा ग्रन्थसम्पादकः प्रथमम् आत्मनः समीपे वर्तमानं हस्तलिखिततालपत्रकोशं समीचीनेन स्पष्टेन सुन्दरेण अक्षरेण लिखेत् आत्मनो हस्ते वर्तमानः कोशः अथवा तालपत्रकोशः यदि समीचीनो भवेत् तर्हि अन्येषां तालपत्रकोशानां साहाय्येन समीचीनं योग्यं सर्वोपकारकं सुन्दरम् आवर्जकं पुस्तकम् अथवा ग्रन्थं सम्पादयितुं सः सम्पादकः क्षमेत सम्पादकः प्रथमं सम्पादनकर्मणि प्रवेशात् पूर्वम् आत्मशक्तिः ज्ञानं च पर्याप्तं वर्तते वा इति ज्ञात्वैव आरभेत अन्यथा अवहेलनाय भवेत् सम्पादकः स्वतालपत्रकोशं लिप्यन्तरे लिखितुं प्रभवति चेत् साधु नो चेत् सः अन्यं यङ्कमपि लेखयितुम् अपि प्रभवति द्रव्यादिदानेन यथा कथञ्चित् प्रप्रथमं लिख्यमानः तालपत्रकोशग्रन्थः सामीचीन्येन भाव्यः तादृशं सामीचीन्यं सम्पादयितुं सम्पादकस्य पूर्णं व्याकरणज्ञानं शास्त्रान्तरज्ञानं साहित्यादीनां ज्ञानं विशिष्य भाषाज्ञानं च अत्यन्तम् आवश्यकं व्याकरणशास्त्रानुसारि सन्धिज्ञानं छन्दोज्ञानं प्रासादीनां ज्ञानं समासज्ञानम् आत्मनेपदपरस्मेपदज्ञानम् इत्येतानि सर्वाण्यपि अनिवार्याणि सन्धिज्ञानं गच्छन् तं पश्यति इति लेखनीये प्रायः तालपत्रेषु गच्छन्तं पश्यति इति स्यात् तत्र कतरत् साधु किं प्रकरणम् इत्याद्यालोचिते कतरत् साधु इति ज्ञायेत छन्दोज्ञानं लेखकस्य छन्दोज्ञानम् अत्यन्तम् आवश्यकं तथा सत्येव ग्रन्थप्रकाशकः सन् योग्यं पुस्तकं ग्रन्थं वा लोकाय अर्पयितुं प्रभवेत् उदाहरणार्थं किञ्चित् लक्ष्मि रसेन्द्रचूडामणिः नामकं चौकम्बामुद्रणालये मुद्रितं पुस्तकं पुनःसम्पादयितुं चतसृभिः मातृकाभिः सह विदेशीयः कश्चन आगतवान् अहं तस्य तस्मिन् कर्मणि साहाय्यम् अकरवं कुत्रचित् तस्मिन् मुद्रितपुस्तके करोति एका दिवसोपनीता इति श्लोकपादः आसीत् तस्य तु रोसु नामकस्य विदेशीयस्य तावत् ज्ञानं संस्कृते नासीत् करोति एका अत्र सन्धिरावश्यकः सन्धौ कृते छन्दः भग्नं भवति एतदधिकृत्य द्वित्रिदिनानि यावत् अहं कृतचिन्तः चिन्तामग्नश्च आसम् तृतीये दिने पूर्वोक्ताः ताः चतस्रः नागरीलिपिमातृकाः अपि आसनोपरि प्रसारितास्सत्यः मम दृष्टिगोचरा भूत्वा झटिति माम् अपगतसन्देहं चक्रुः तच्च इत्थं स च शब्दः एका इति न अपि तु राका इति अधुना ज्ञातं पूर्णिमावाची स राका शब्दः प्रकरणानुसारं च राका इत्येव साधु अद्य सन्धिर्नावश्यकः अपि तु दिवसोपनीता शब्देन राकाशब्दस्य समासः अद्य करोति राका दिवसोपनीता इति समीचीनश्लोकपादः मुद्रितपुस्तकं लेखककृतप्रमादेन दुष्टतां यातं छन्दोज्ञानम् अत्यन्तम् आवश्यकम् इत्यस्य एतन्निदर्शनं स्यादिति धिया एतत् प्रदर्शितं तस्मात् कारणात् लेखकः तालपत्राणाम् अथवा पाण्डुपत्राणां प्रतिलिपिकरणसमये अत्यन्तं जागरूकतया अवधानपूर्वकं च कुर्यात् नो चेत् तत्र बहुविधप्रमादानाम् आपत्तिं जनयेत् तदनवधानम् उदाहरणार्थं तृतीयपङ्क्त्यन्ते आहुः इति वर्तते षष्ठपङ्क्त्यन्ते च आहुः इति वर्तते तर्हि
तृतीय पंक्त्यन्ते विद्यमानं आहुः इति पदं विसृज्य षष्ठ पंक्त्यन्ते विद्यमानं आहुः इति पदेन सह अन्याः पंक्तिः लिखति चेत् विषयलोपः भवेत् अनुस्यूततभङ्गोऽपि स्यात् यथा तादृशम् अनवधानं दूरीकर्तुं शक्येत तथा लेखकेन प्रयत्नीयं मानदण्डम् अथवा मापनदण्डं साहाय्यकं कृत्वा तादृश अनवधानजनितं दोषं दूरीकर्तुं क्षमेत लेखकः पृष्ठसङ्ख्याप्रयुक्तदोषोऽपि कदाचित् महत् कष्टम् आपादयेत् वक्षमाणोऽप्ययं मम अनुभवजनितो विषयः कस्माचित् ग्रन्थालयात् ऋणत्वेन कश्चन पाण्डुपत्रकोशः स्वीकृतः तस्मिन् कोशे प्रतिलिपि क्रियमाणे पृष्ठसङ्ख्या सप्तचत्वारिंशत् इत्यस्य स्थाने सप्तपञ्चाशत् इत्यासीत् सः विषयः मयि वर्तमानायां पञ्जिकायां पञ्जिका नाम डैरी पञ्जिकायाम् उट्टङ्कितः तत् कोशलेखनसमाप्त्यनन्तरम् अधिकारिभिः प्रेषितं तत्र कोशाधिकारिणः पृष्ठसङ्ख्यां गणयामासुः दशपृष्ठानि न्यूनानि आसन्निति ते दोषमारोप्य पत्रं प्रेषितवन्तः अवधानपूर्वकं कोशस्थं सङ्ख्यादोषं निर्दिश्य पत्रप्रेषणानन्तरं ते अभवन् समाहितचित्ताः अन्यश्च कश्चन अनुभवः यथा कश्चन तालपत्रकोशः ऋणत्वेन स्वीकृतः मासत्रये प्रत्यर्पयिष्यते इति समयं कृत्वा स प्राप्तः दत्तः अवधिः समाप्तः कोशाधिकारिभिः पत्रं प्रेषितं यत् इतोपि पञ्चदशदिनानि अधिकतया अवकाशः दीयते तावता कालेन यदि अस्मभ्यं तालपत्रकोशः न प्रत्यर्प्यते अपराधकृतदण्डत्वेन बहुधनं देयं स्यादिति तद्दृष्ट्वा चतुराः मम अधिकारिणः चतुर्भ्यः पण्डितेभ्यः पत्राणि विभज्य दत्त्वा लेखनकार्यं समापयितुम् उक्तवन्तः लेखनकार्यं च अल्पेनैव कालेन सुलभया रीत्या समापितं कदाचित् एतादृश्यः अपि परिस्थितयः जायेरन् इति वक्तुकामः इमं विषयं प्रास्थापयम् ऊवे स्वामिनाथवर्याणां तमिळ्भाषायाः पितामहः इति प्रथितयशसां गुरवः मीनाक्षिसुन्दरं पिळ्ळै महाशयाः तेषामपि कदाचित् एतादृशी विकटा परिस्थितिः जाता तां विकटां परिस्थितिं समर्थयितुं मीनाक्षिसुन्दरं पिळ्ळै महाशयाः पूर्वोक्तवदेव बहुभ्यः तालपत्राणि विभज्य लेखितुं दत्तवान् समाप्त्यनन्तरञ्च उचितायै संस्थायै प्रेषितवान् इति एवमेव पाण्डुपत्रकोशाणां लेखनसमये अपि जागरूकता अत्यावश्यकी ते कोशाः बद्धाः न भवेयुः एकैकमपि पत्रं पृथक् पृथक् स्यात् यदि तत्र लेखकः निरवधानो भवति पत्रं कुत्रचित् डयेत डयित्वा च अदर्शनं विनाशं वा गच्छेत् तदपि कष्टम् अतः पूर्णावधाने सन् लिखितपत्राणां लेखनीयपत्राणां च उपरि भारपूर्णं यत्किञ्चित् वस्तुजातं निक्षेप्यमाणं सत् तस्याः आपदः रक्षितो भवति लेखकः तालपत्रकोशं दृष्ट्वा लेखितुम् अनुभवजन्यज्ञानम् अत्यन्तम् आवश्यकम् आत्मनः विद्यां समाप्य कृतविद्यः प्राप्तोपाधिश्च सन्नपि हस्तलिखिततालपत्रकोशलेखनं तथा न सुकरं भवति हस्तलिखितमातृकायाः एकैकोऽपि लेखकः एकैकां शैलीम् अनुसरेत् विशिष्य ग्रन्थाक्षरमातृकासु कर्णः कण्ठः अनयोर्भेदो न भवेत् कुत्रचित् अनावश्यकतया अक्षरस्य द्वित्वं दृश्येत प्रकरणानुसारं कर्णः इति युक्तो वा कण्ठः इति युक्तो वा इति प्रकरणज्ञानवता भाव्यं किञ्च ग्रन्थाक्षरमातृकासु अनुस्वारस्य प्राचुर्यं प्राधान्यं च दत्तं स्यात् यतोहि परसवर्णाक्षरलेखनापेक्षया तालपत्रे लेखकानाम् अनुस्वारलेखनं सौकर्याय भवति त्वं करोषि इत्यत्र यद्यपि विकल्पो भवति तथापि विकल्परहितनित्यस्थलेषु सम्यग् आलोच्य लेखनं वरं तं तु मालिक इत्येकं वाक्यं तं शब्दं नालिक इति वाक्यस्य अर्थः इदमेव वाक्यं यदि परसवर्णयुक्तं स्यात् तं तु मालिक इति लिखिते भ्रमं जनयेत् अर्थबोधो न भवेत् अद्यत्वे बहवः उच्चतमशिक्षायोग्यतां प्राप्तुं हस्तलिखिततालपत्रकोशानां ज्ञानं विनैव स्वकार्यम् उपक्रमन्ते तन्न साधु
ते तु अन्येषां साहाय्येन धनादिकं दत्त्वा स्वकार्यं समापयन्ति। एतादृशेन कार्येण तेषां को लाभः? लोकस्य अथवा समाजस्य वा को लाभः? एषा काचन विशिष्टा कला। एतस्मिन् क्षेत्रे सम्पाद्यमानं ज्ञानं विशिष्टं विलक्षणं च भवति। एतादृशस्य ज्ञानस्य उत्पादनार्थं नास्ति विद्यालयः, नास्ति च कलाशाला। आत्मोन्नत्यै आत्मनैव क्रियमाणो विशिष्टः अभ्यासः अस्य कृते आवश्यकः। पूर्णाभ्यासस्य प्राप्त्यनन्तरमेव प्रतिलेखनकर्मणि अथवा ग्रन्थसम्पादनकर्मणि तादृशैः प्रवेशः कार्यो भवति। हस्तलिखिततालपत्रकोशानां केवलं पठनं, लिप्यन्तरे लेखनम् एतन्मात्रं तालपत्रज्ञानाय न कल्पेत। वस्तुतो बहुविधेषु हस्तलिखिततालपत्रकोशेषु बहुप्राचीनाः ये च सुतराम् अनधिरूढयन्त्राः केवलं हस्तनिर्मिततालपत्रकोशाः महत्वपूर्णाः भवन्ति। किञ्चित्कालं यावत् प्राप्तकोशाभ्यासः निपुणो भवितुं नार्हति। तालपत्रकोशलेखनं पठनं तद्विषयज्ञानं च ज्ञानवर्धकं श्रेयसे शान्तये मोक्षाय च भवति। मनुष्यस्य हस्तलिखिततालपत्रकोशपठनेन लेखनेन च तीव्रा प्रगतिः भवति इत्यमुं विषयं निश्चित्य कविः दण्डी कथयति। इह शिष्टानुशिष्टानां शिष्टानामपि सर्वथा वाचामेव प्रसादेन लोकयात्रा प्रवर्तते। इदमन्धं तमकृत्स्रं जायेत भुवनत्रयं यदि शब्दाह्वयं ज्योतिः आसंसारं न दीप्यते इति। किञ्च अस्मात्पदाद् अयमोर्थो बोद्धव्यः इति ईश्वरसङ्केतः व्याप्तिः इति एकैकमपि पदं वेदवाङ्मयद्वारा सङ्केतितं वर्तते। एकैकापि वाक् वाग्देवी भवति, वाग्देवी च प्रसादनशीला। एकः शब्दः सम्यक् जातः, सुष्ठु प्रयुक्तः, स्वर्गे लोके कामदुग् भवति इति एकः पूर्वपरयोरिति सूत्रस्थभाष्योक्तिवत् सुष्ठु प्रयुक्ताः शब्दाः स्वर्गाय कल्पन्ते इति। लोके एतादृशः शपथः कस्यां भाषायां वर्तते? न भवति, न भवितुमर्हति। संस्कृतभाषायाः मात्रं तादृशी विशिष्टा शक्तिः वर्तते, यतोहि सा वाग्देवी या च प्रसादनक्षमा। किञ्च तालपत्रकोशं दृष्ट्वा लेखकानाम् इदम् अवधानम् अत्यन्तम् आवश्यकं भवति यत् तालपत्रेषु यदा लेखनदोषाः लेखकैः क्रियन्ते ते न मार्जिताः भवन्ति, अपि तु त्रुटिताक्षराणाम् अधस्तात् बिन्दून् निक्षिपन्ति। इयमेका शैली हस्तलिखिततालपत्रेषु वर्तेत इत्ययं विषयः लेखकैः अथवा पुस्तकसम्पादकैः अवश्यं ज्ञातव्यः। ते लेखकाः कदाचित् बिन्दून् निक्षिपेयुः आहोस्वित् कोष्ठे। एतत् प्रभृति एतत्पर्यन्तं दोषो वर्तते इत्यमुं ज्ञापयितुम् उभयोरपि पार्श्वयोः कोष्ठकं कृत्वा सूचयेयुः। तमिल्भाषासम्बन्धितालपत्रेषु केषाञ्चन लेखकानां शैली भवति यत् व्यञ्जनाक्षराणाम् उपरि बिन्दु अनिक्षेपः, अथापि बिन्दुसहिततया पठनीयमिति प्राप्तानुभवानां सकाशात् ज्ञायते। केषुचित् तालपत्रेषु यदि कोऽपि भागो विसृष्टस्तर्हि यत्र कुत्रापि कोणे हंसपादचिह्नं कृत्वा विसृष्टं भागं समुचिते स्थाने योजयितुं सूचयेयुः। किञ्च अन्यदेकम् उदाहरणं यच्च अनुभवलब्धं तर्हि निर्देष्टव्यं भवति। तद्यथा मतङ्गपरमपारमेश्वर आगमसम्बन्धिषु उपलब्धेषु तालपत्रकोशेषु मध्ये लोपः सर्वत्र दृष्टः, अथापि महता प्रसादेन तत्र अन्वेषणे क्रियमाणे काश्मीरनगरे केवलं सारदाक्षरसहिता तालपत्रमातृका उपलब्धा, यस्याञ्च मतङ्गपारमेश्वर आगमसम्बन्धी विषयः पूर्णतया उपलब्धः। यश्च सम्पूर्णस्य मतङ्गपारमेश्वर आगमस्य मुद्रापणे उपयोगाय अभवत्। फ्रेञ्च् इन्स्टिट्यूट् आफ् इण्डालजी पुदुच्चेरी इति नाम्नि कार्यालये ये आसन् सञ्चालकाः फिलियोसा नामानः, तेषाम् आशयो भवति यत् हस्तलिखिततालपत्रेभ्यः तस्यामेव लिप्याम् अथवा लिप्यन्तरेषु ये प्रतिलेखनं कुर्वन्ति तैः ध्यानपूर्वकं लेखनीयं। तत्र वर्तमानाः विषयाः तथैव लेखनीयाः। परिष्कारादिकरणे लेखकस्य ईषदपि अधिकारो नास्ति। कृतश्चेत् परिष्कारः
अमूल्यस्य तस्य तालपत्रकोशस्य मौलिकत्वं नष्टं भवति इति। किञ्च संस्कृतभाषायाः महत्त्वं लिङ्गे द्विवचने समासे अव्ययादौ च वर्तते। लिङ्गज्ञानं विना ग्रन्थं सम्पादयितुं न कोऽपि प्रभवति। भारते वर्तमानासु भाषासु न कस्यामपि भाषायां द्विवचनस्य उपयोगः क्रियते। संस्कृतभाषायाः ऋते दिवा इत्यव्ययपदम् आकारान्तस्त्रीलिङ्गपदमिति भ्रमं प्राप्नुयुः केचन। अतः संस्कृतभाषायां लिङ्गादिज्ञानं दृढज्ञाने सम्पादिते सत्येव पुस्तकादिसम्पादनं सुकरं भवति। निम्नोक्ते फ्रेञ्च् इन्स्टिट्यूट् आफ् इण्डालजी इति समालोचनात्मके कार्यालये महाभाष्यप्रदीपव्याख्यानानि इति भगीरथप्रयत्नसदृशं महान्तं ग्रन्थं युनेस्को द्रव्यसाहाय्येन द्वादशवर्षावधौ यथा कार्यं समाप्येत तथा काचन आयोजना कृतायां तस्याम् आयोजनायां सफलतामपि प्राप्नोत्। न कुत्रापि न केनापि मुद्रितपूर्वाणि महाभाष्यव्याख्यानानि तया संस्थया 22 तालपत्रपाण्डुपत्राणां साहाय्येन पुस्तकानि प्रकाशितानि। नियमेन प्रतिवर्षं सा फ्रेञ्च् इन्स्टिट्यूट् संस्था एकैकभागात्मकं शिशुं प्रासूत अथवा एकैकं भागं मुद्रापितवती। एवं द्वादशवर्षाभ्यन्तरे यथा सर्वेऽपि भागाः मुद्रिताः स्युः तथा महान् प्रयत्नः कृतः सफलता च प्राप्ता। एवमेव अस्मिन् समालोचनकेन्द्रे बहवो विभागाः सन्ति येषु च नियमेन तत्तद्विभागसम्बद्धग्रन्थाः प्रकाशिताः सन्ति प्रकाशयिष्यन्ते च। एतस्य सर्वस्य निदानं भवति हस्तलिखिततालपत्रकोशः। तालपत्रकोशो नाम पूर्वार्जितं वित्तं। तादृशं वित्तं सर्वदा च रक्षणीयम्। अन्वेषणं विद्या अन्विष्यते, वृत्तिः अन्विष्यते, धनम् अन्विष्यते, वरः अन्विष्यते, वधूश्च अन्विष्यते। एतेन सह हस्तलिखिततालपत्रकोशेषु अन्वेषितेषु सत्सु ते कोशाः उचितं स्थानं सम्प्राप्य प्रयोजनवन्तः भवेयुः। बहवः जनाः अहो हस्तलिखिततालपत्रविषये शून्यज्ञानाः भवन्ति। अस्माकं भारतदेशस्य देशस्य बहुविधवित्तजातेषु इदमप्येकं वित्तमिति सर्वैः ज्ञातव्यं। जर्मनी प्रभृतिदेशान् प्रति अस्मद्देश हस्तलिखिततालपत्रकोशाः बहवः गतप्रायाः। अस्मद्देशे ये न सन्ति ते सर्वे तत्र वर्तन्ते। विदेशीयाः हस्तलिखिततालपत्राणां महिमानं सम्यग् ज्ञातवन्तः। ये साम्प्रतम् अवशिष्टाः तालपत्रकोशाः तेषां रक्षणम् अस्मद्हस्ते वर्तते। ये कोशाः असमुचितस्थाने वर्तन्ते तेन को लाभः। अतः यत्र यत्र तालपत्रकोशाः वर्तेरन् तत्र तत्र गत्वा तैः सह सम्भाष्य कोशानां महत्त्वं तेभ्यः प्रतिपाद्य यथा ते तान् उपयुञ्जीरन् तथा प्रयत्नः कर्तव्यः। अन्यथा समुचितेषु अथवा संस्थासु यथा कथञ्चित् तान् आनाय यथा ते उपयुक्ताः भवेयुः तथा करणम् एकैकस्यापि भारतीयस्य कर्तव्यं भवति। पूर्वोक्त फ्रेञ्च् इन्स्टिट्यूट् आफ् इण्डालजी इति संस्थानमपि एवमेव प्रतिवर्षं वर्षान्ते डिसेम्बर् मासे कार्यालये शिष्टं धनं हस्तलिखिततालपत्रक्रयणाय उपयुज्यमानं वर्तते। अनया रीत्या सम्पादिताः कोशाः एव तत्र सहस्रशः सन्ति। अस्माकं केन्द्रसर्वकारोऽपि हस्तलिखिततालपत्रकोशकृते पाण्डुपत्रकोशकृते च बहुधनं विभाज्य बहून् पण्डितान् तत्र सम्प्रेष्य कोशानां महत्त्वं यथा ते जानीयुः तथा व्यवस्थां कर्तुं प्रयतमानोऽस्ति। जर्मनी प्रभृतिदेशान् प्रति प्रेषितेष्वपि तालपत्रकोशेषु अवशिष्टा एव कोशाः लक्षशो वर्तन्ते। ते कुत्र कस्य सविधे वर्तेरन् इति ज्ञात्वा पण्डिताः तत्र गत्वा सम्यक् प्रतिपादयन्ति। महानसोपरि वृता वर्तमानां स्थान् अवतार्य संशोध्य ते रक्षणीयाः इत्यादि बहुविधजागरूकता उत्पादनं अनिवार्यं भवति। इदमस्माकं धनम्। एतद् रक्षणीयम् अस्माभिः। रक्षितं सत् क्षेमम् आवहति इत्यादि बहु उक्त्वा ते प्रोत्साहनीया भवन्ति। पूर्वमेव उक्तं यत् नगरतार् इति जनसङ्घः तालपत्रकोशान्
पूजा सामग्रीवत् महता आदरेण महत्या भक्त्या च पालयन्ति इति तदेव साधु तादृशमेव ज्ञानं सर्वेषां आवश्यकं नास्ति च एतादृशं ज्ञानं उत्पादनीयं सामभिर्वचोभिः नास्ति चेत् तादृशं ज्ञानं उत्पादनीयं सामभिर्वचोभिः मातृकाणां संग्रहः अद्यत्वे सर्वत्र ग्रन्थालयाः वर्तन्ते सरस्वतीभवन ग्रन्थालयः काशी सरस्वतीमहाल ग्रन्थालयः तञ्जावूरी अडयार् नगरस्थः ग्रन्थालयः मद्रास् नगर विश्वविद्यालयीय ग्रन्थालयः इत्याद्यनेके प्रशस्ताः तालपत्र ग्रन्थालयाः वर्तन्ते सामान्य ग्रन्थालयेषु मुद्रितपुस्तकानि स्युः उक्तेषु ग्रन्थालयेषु तालपत्रकोशाः प्रमुखतया प्रधानतया वा वर्तेरन् मुद्रितपुस्तकानाम् आयुः प्रायः शतं वर्षाणि ज्यायसापक्षेण तेषां जीर्णतादशायां पुनर्मुद्रणद्वारा तान् जीवयितुं शक्नुमः तालपत्रकोशास्तु न तथा भक्त्या श्रद्धया च उपयुज्यमानाः तालपत्रकोशाः सहस्रं वर्षाण्यपि तिष्ठन्ति आङ्ग्लानां शासनात् पूर्वं सर्वे भारतीयाः संस्कृतज्ञाः आसन् तालपत्रकोशानां महत्त्वं ते ज्ञातवन्तः पर्याप्तं च संस्कृतज्ञानं तेषाम् आसीत् अद्यत्वे तु सुतरां परिणतम् आङ्ग्लभाषाव्यामोहः संस्कृतज्ञानाभावश्च कारणम् एतस्य अतः यत्र यत्र येषां सविधे तालपत्रकोशाः वर्तेरन् इति ज्ञात्वा यथा कथञ्चित् तान् कोशान् सम्प्राप्य स्वगृहे वा संस्थायां वा संरक्ष्य सङ्ग्राह्याः भवन्ति अनुक्रमणिकाकरणं यदा वा केनचित् बहवः तालपत्रकोशाः सङ्गृहीताः भवन्ति तेन सङ्गृहीतानां कोशानाम् अनुक्रमणिकाकरणं सुलभाय भवति कोशानां नाम्नोनुगुणं विषयानुगुणं वा कर्तुं शक्यते अनुक्रमणिका अनुक्रमणिकायाः अर्थः कैट्लाग् इति तालपत्रस्य प्रधानविषयः ग्रन्थकर्तुः नाम लिपेर्नाम कति पत्राणि प्रतिपत्रं कियत्यः पङ्क्तयः पटलानाम् अथवा अध्यायानां विवरणं पटले वर्तमानाः अवान्तरविषयाः ग्रन्थसमाप्तिः तालपत्रकोशस्य दैर्घ्यं परिणाहः मातृकायाः परिस्थितिः भग्नः उत अभग्नः उपसंहारः वर्तते वा न वा इत्येते सर्वेऽपि विषयाः अनुक्रमणिकायाम् अन्तर्भूताः भवन्ति केचन तालपत्रकोशाः तथापि भवन्ति यथा वा एकस्मिन् अनेके विषयाः स्युः तालपत्रकोशानां पालनं तालपत्राणां सङ्ग्रहापेक्षया सङ्गृहीतानां तालपत्रकोशानां श्रद्धापूर्वकं पालनं अत्यन्तावश्यकं योगक्षेमं वहाम्यहम् इति भगवता श्रीकृष्णेन उक्तं धनादिकं महताश्रमेण सम्पाद्यते तथा सम्पादितस्य धनस्य रक्षणं ततोऽपि कष्टं तद्रक्षणं भगवदनुग्रहेण एव भवति तथैव श्रमेण सम्पादितानां तालपत्रकोशानां संरक्षणं भक्त्या श्रद्धया आदरेण च कार्यं तालपत्रकोशाः शिशुसदृशाः ते मृदुना हस्तेन शनैश्च स्प्रष्टव्याः यतो हि ते मृदवः काठिन्ये आचरिते मृदवः ते कोशाः जीर्णाः अथवा भग्नाः भवेयुः तालपत्रकोशस्य आवश्यके भवतः ते द्वे अपि पालके भूत्वा तालपत्रकोशं आत्मन्त्यन्तर्गमयतः कोशस्य उभयोरपि पार्श्वयोः वर्तमानयोः रन्ध्रयोः रज्जुप्रदेशद्वारा बन्धनं सुकरं भवति बन्धनं च दृढतया कार्यं लेखनसमयम् अथवा पठनसमयं विहाय अन्येषु समयेषु ते बद्धाय एव भवेयुः तथा सति चिरं तिष्ठति तालपत्रकोशः किञ्च तालपत्राणि आक्रम्य भक्षितुं क्रिमिकीटादयः सिद्धा भवेयुः क्रिमिकीटानाम् आक्रमणात् पूर्वमेव पूर्वस्मिन् काले बिम्बपत्रसारेण सह इङ्गालचूर्णं सम्मिश्र्य लेपनं क्रियमाणम् आसीत् व्यक्तिगतं परिमितं च तालपत्रं भवति चेत् एतत् साध्यं भवति यत्र बहवः तालपत्रकोशाः भवन्ति तत्र सङ्गृहीततालपत्राणां रक्षणाय अद्यत्वे लेमन् ग्रास् आयिल् इति कश्चन तैलविशेषः उपयुज्यते तैलस्य लेपनात् पूर्वं सूक्ष्मया
आगर्षण्या, आगर्षणे नाम ब्रश, अथवा मृदुलया मार्जन्या तत्र लग्नाः धूलयः दूरीकर्तव्याः। तदनन्तरं च उक्ते तैले लिप्ते सति दशवर्षाणि यावत् मातृका अथवा तालपत्रकोशः रक्षिता तिष्ठति। लिप्यन्तरेषु लेखनं प्रायः सर्वासु भारतीयभाषासु हस्तलिखिततालपत्रकोशाः उपलभ्यन्त इति पूर्वमुक्तं। ते कोशाः नन्दिनागर्यां लिखिताः भवन्तु आहोस्वित् ग्रन्थलिप्यां, तेषां लिप्यन्तरे लेखनं सर्वजनसौकर्याय भवति। साम्प्रतं प्रायेण भारतीयाः विदितना देवनागरीलिपयो भवन्ति, तादृश्यां लिप्यां परिवर्तितं चेत् सर्वजनसौकर्यं भवति। लिप्यन्तरे कार्पासपत्रेषु अथवा काकिदपत्रेषु लेखनं ट्रान्स्क्रिप्ट् इति कथ्यते। पत्रलिखितपुस्तकमिति संस्कृते वक्तुं शक्यते। एतत् असकृत् उपयोक्तुं पठितुम् अन्येभ्यो दातुं च शक्यते। सकृल्लिखितं सत् अद्य आविष्कृत ज़ेराक्स् प्रतिकृतियन्त्रसाहाय्येन बह्वीः प्रतिकृतीः प्राप्तुं शक्नुमः। तादृशो लाभः प्रतिलेखनेन जायते। तालपत्राण्यपि प्रतिकृतिः कृतिः कर्तुम् अनुकूलतया यन्त्राणि आविष्कृतानि वर्तन्ते। प्रतिलिपीकृताः तालपत्रकोशाः अथवा तालपत्रकोशेभ्यः प्रतिलिपिं नीताः कोशाः रक्षिताः सन्तः समालोचनकार्याय शोधकार्याय सौकर्यम् आवहति। एवं बहुषु प्रकारेषु उपयुक्तेषु सत्सु कोशोऽपि रक्षितो भवति, शोधकार्यमपि सुकरं भवति। एवम् एकैकस्मिन्नपि तालपत्रकोशे वर्तमानो विषयः हस्तलेखनद्वारा पत्रेषु आरोपणानन्तरं पुस्तकवत् सम्पाद्य बहूनि पत्रलिखितपुस्तकानि ट्रान्स्क्रिप्ट् आख्यानि सङ्गृहीतानि स्युः। अनेन तालपत्रकोशः पत्रलिखितकोशः उभावपि रक्षितौ भवतः। सङ्गकालीनमूलभूतानि तमिल् काव्यानि कानिचित् समुद्रे मग्नानि इति तत् पूर्वमेव जागरूकतया मूलकोशेभ्यः प्रतिलिपीकृतानि रक्षितानि इति च अत्यभिनवा पत्रिका वार्ता। कोशपठनम् अथवा मातृकापठनं मुद्रितपुस्तकानाम् उपयोगः यदा आरब्धः तदा प्रभृति तालपत्रपठनं समाप्तप्रायम् अभवत्। कैशिकद्वादशीदिने विष्णुवालयेषु कैशिकपुराणपठनं तालपत्रलिखितं दृष्ट्वा भवति। एतदन्तरा सामान्यतः साक्षात् तालपत्रपठनं न कुर्वन्ति अद्यत्वे, तत्र मुद्रितपुस्तकानि अपराध्यन्ति। तालपत्रस्थ विषयलेखनानन्तरं लिखितपुस्तकेन सह अन्येन येन केनापि पण्डितेन सह तालपत्रकोशपठनं अक्षरदोषान् पददोषान् वाक्यदोषांश्च दूरीकरोति। सहैव एकस्मात् वाक्यात् अन्यस्मिन् वाक्ये प्लुतौ जातायां सत्यां तत् प्लुतिजनितदोषोऽपि दूरीकृतो भवति। केचित् तालपत्रकोशात् लेखनानन्तरं पठनं विनैव निक्षिपेयुः, तन्न समीचीनं। तालपत्रकोशाल्लेखनसमनन्तरमेव लिखितपुस्तकेन अथवा मुद्रितपुस्तकेन सह पठनं अत्यन्तम् आवश्यकं। तेन तालपत्रकोशनपठनपरिचयोऽपि भवति, दोषाः अपि दूरीकृताः भवन्ति। तालपत्रेषु विरामादिचिह्नानि न भवेयुः। अभावेऽपि विरामचिह्ने अनुभवजनितज्ञानेन परिचयजनितज्ञानेन कुत्र कुत्र शनैः पठितव्यं, कुत्र च वेगेन पठितव्यं, कुत्र च स्थापनीयम् इत्यादयो बहवो विषयाः ज्ञाताः भवन्ति तालपत्रकोशपठनेन। सर्वेऽपि तालपत्रकोशाः निर्दुष्टाः इति वक्तुं न शक्यते। यः कश्चित् दोषः तत्र स्यादेव, करकृतदोषाणां पदादिदोषाणां च कृते सम्भवो अस्ति। गुणाक्षरन्यायेन कांश्चन मुख्यान् वर्णान् कृमिकीटाः भक्षयेयुः, नाशयेयुः। तालपत्रेषु लेखनकार्यं कुर्वाणाः सर्वेऽपि पण्डितप्रकाण्डाः भवितुं नार्हन्ति, साधारणाः अपि लिखेयुः। अतः दोषाणाम् आपतनस्य स्थानानि बहूनि भवन्ति। उदाहरणार्थं कस्मिंश्चित् तालपत्रे मया साक्षात् दृष्टं यत् श्रीवत्साङ्क इत्यस्य स्थाने श्रीवत्साङ्ग इति, स एव दोषः पुनः पुनः क्रियमाणः आसन्, लेखकः साधारणज्ञानवान् इति निर्णेतुं शक्यते। बहुभिः तालपत्रकोशैः सह पठनद्वारा तोलनेन
दोषाः दूरीकृताः भवन्ति अतः हस्तलिखित तालपत्र संकोशेषु दोषभूयिष्ठेष्वपि ते आदरपूर्वकं स्वीकार्याः यतोहि तेषु अमूल्याः विषयाः भवेयुः पुनः पुनः उच्यमानो अथवा पुनः पुनः रुच्यमानो विषयो भवति यत् हस्तलिखित तालपत्रकोशानां पुनः पुनः पठनं महते अभ्यासाय परिचयाय भवतीत्येव प्राध्यापकानां के टी पाण्डुरङ्गी महाशयानां पुस्तकानुसारं संस्कृततालपत्रकोशाः ये सन्ति ते सर्वे निधिभूताः कोशाः एव तादृश्यः ताः मातृकाः अत्यधिकान् अतिमुख्यान् चरित्रसम्बन्धनो विषयसम्बन्धिनो विषयान् वितरन्त्यस्मभ्यं तालपत्रलेखनं पठनं अवगमनं सङ्ग्रहणं लिप्यन्तरलेखनं पुस्तकत्वेन सम्पादनं एतत् सर्वं सर्वविधं क्षेमम् अनुत्तमां प्रगतिं च जनयतीत्यत्र न कोऽपि संशयलेशः तालपत्रकोशपठनसमये यदि मुख्यतराः अंशाः भवेयुश्चेत् तान् पञ्जिकायाम् अथवा स्मरणार्थचिह्नपुस्तिकायां लिखितुं न विस्मरेत् यथा वा देवारामोद्भवं पुष्पं गृहदेवाय नार्चयेत् इतिहासः पूर्वचरितसङ्कीर्तनं पुराणं वंशाद्यनुकीर्तनं आत्मन आकाशस्सम्भूतः इति श्रुतेः आकाशादीनामपि कार्यत्वादित्यत्र आकाशादिकम् आत्मनः सकाशात् क्रियां विनैव उत्पद्यते आभूतसम्प्लवम् अवस्थानाच्च नित्यत्वम् ओदनादेस्तु क्रियानिष्पन्नस्य शीघ्रं विनाशाद् अनित्यत्वम् अक्षरं व्यञ्जनसहितः अच् धान्यवाचिनो अनुशब्दस्य आद्युदात्तत्वं परिमाणवाचिनो अनुशब्दस्य अन्तोदात्तत्वम् इत्यादयस्ते अपूर्वाः विषयाः रामायणमहाभारतकाव्यनाटकादिभ्यः सङ्गृहीताः मुख्यतराः विषयाः सुभाषितनाम्नि पृथक्तया पुस्तकेषु दत्तवन्तः अस्माकं गुरवः तद्वदेव तालपत्रलेखनसमये पठनसमये वा मुख्यतरत्वेन परिगृह्यमाणाः सर्वेऽपि विषयाः रक्षिताः अङ्किताश्च यदि भवेयुः तर्हि समये भाषणाद्यवसरे उपयोगाय भवेत् तालपत्रेषु लेखनसामग्री पुराकाले राजानः सर्वान् विषयान् लेखितुं लेखनसामग्रीत्वेन पक्षिणां पक्षान् उपयुक्तवन्तः पश्चात्काले काचप्राप्ते काचपात्रे मषीं प्रपूर्य अयसा निर्मितेन कलमाग्रेण लिखितवन्तः ततः परं मषीपूरितं काचपात्रं दूरीकृत्य कलमे एव अथवा लेखन्यामेव मषीं प्रपूर्य लिखितवन्तः तदनन्तरं च लेखन्याभ्यन्तरे एव मषीं प्रपूर्य मषीनालसहितलेखन्याः साहाय्येन अलिखन् नागरिकतायाः तीव्रतरप्रगत्या यदा गणकयन्त्रम् आविष्कृतं तदा कम्प्यूटर् इण्टर्नेट् इत्यादि साहाय्येन पूर्वोक्ताः सर्वाः अपि सामग्र्यः विसृष्टाः अभवन् नागरिकतायाः वास्तविकः स्वभावः अस्ति यत् पुरातनानां पूर्णतो नाशनं मूलतो वा वैज्ञानिककृतः मनुष्यकर्तृकः यः कोऽपि वा विभागः भवतु औषधं वा यन्त्रं वा नवीनं प्राचीनं नाशयेदित्येव महर्षिभिः कृताः सर्वेऽपि विषयाः अद्यावधि ईषदपि परिणामं विना विकारं विना तथैव वर्तन्ते अयमेव भेदः वैज्ञानिककृतानां ऋषिकृतानां च पूर्वोक्ताभिः याभिः काभिरपि सामग्रीभिः तालपत्रेषु लिखितुं न शक्यते तदर्थं विशिष्टा काचन अयश्शलाका स्यात् कठिनतीक्ष्णाग्रभागवती कण्टकः लोहकण्टकः अथवा अयश्शलाकः मृदुलस्निग्ध अग्रभागशलाका इत्यादि लेखनसामग्र्यः द्विप्रकारा अयश्शलाका तालपत्रलेखनाय उपयुज्यते कर्णाटकादिषु कून्दप्पनै इति तालवृक्षपत्रेषु मृद्व्या शलाकया लिखेयुः यतोहि कून्दप्पनै तालवृक्षपत्राणि अकठिनानि भवेयुः तेषु पत्रेषु मृद्व्या श्लक्ष्णया च लेखन्या तत्र लिखेयुः उत्तरभारते तु केचन भूर्जपत्रेषु लिखेयुः तन्त्रशास्त्रेष्वपि यन्त्रादीनां लेखनाय भूर्जपत्रं निर्दिशन्ति महान्तः भूर्जपत्राणि हिमालयपरिसरेषु लभ्येरन् इति महतां कथनं केरलद्राविड आन्ध्रप्रदेशेषु तालवृक्षाणां बाहुल्यात्
तालपत्रेषु लेखनं तेषां सुकरमासीत् प्रायः तालपत्रकोशायाः कोशाः एव प्राचुर्येण लभ्यन्ते अन्येपि केचन विषयाः लेखनसामग्रीविषये पत्रविषये च आकरत्वेन उक्ताः सन्ति ते च इत्थम् अपचितवटपत्रजालगर्भे नखशिखरेण दृढं लिलेख तावत् इत्ययं प्रमाणभूतो विषयः पतञ्जलिचरिते एतेषां शुकोदरसुकुमारे नलिनीपत्रे पत्रच्छेदभक्त्या नखैर्निक्षिप्तवर्णं कुरु इत्यभिज्ञानशाकुन्तले पञ्चमाङ्कात् परं भूर्जे वा तालपत्रे वा तथा वाचाण्यपत्रके विना गुरुं च देवेशि पुस्तके कारयेत्प्रिये शम्भवे स्वर्णपात्रे च ताम्रपात्रे च शङ्करी अन्यवृक्षत्वचा देवी तथा केतकीपत्रके मृत्ताम्रपत्ररौप्ये वा वटपत्रे वरानने अन्यपत्रे वा सुदले लिखित्वा यस्समभ्यसेत् योगिनी तन्त्रोक्तप्रकारेण नखमपि लेखनसामग्रीत्वेन उक्तम् एवम् अस्मिन् अनेके विषयाः उक्ताः हस्तलिखिततालपत्रकोशाः तेषां लेखनं पठनम् अभ्यासः ज्ञानम् एतत् सर्वम् अस्य क्षेत्रस्य वैशाल्यं निरूपयति तथा च अयश्शलाकादिलेखनसामग्र्यः तालपत्रे लेखितुं बहु उपकुर्वन्ति अनेकार्थाः धातवः इति वैयाकरणमतानुसारेण लिखधातोः लिख अक्षरविन्यासे इति धात्वर्थेन सह अन्येऽप्यर्थाः भवन्ति उल्लेखनं तक्षणं चित्रलेखनम् इत्यादयः मसीपर्यायाः शब्दाः अनेके भवन्ति ते तु मसी मषिः मसिका मसीजलं मलिनाम्बु पत्राञ्जनम् अञ्जनं कालिका काली वर्णिका इति रक्तवर्णमसी चेत् अलक्तरसः अलक्तकः अलक्तकम् इति केचन तालपत्रकोशाः मसीं विना लिखिताः स्युः तादृशाः कोशाः पठने श्रमं जनयेयुः मसी साहाय्येन लिखिताश्चेत् पठनं सुलभं भवति अतः मसी अत्यन्तम् आवश्यकी मसीलिप्ते तालपत्रे मसी लग्ना भवति मस्यां लग्नायां तालपत्रे वर्तमानाः विषयाः स्पष्टाः भवन्ति मसीं स्थापयितुं काचादिपात्राणि उपयुक्तानि भवन्ति तादृशानि पात्राणि मसीपात्रं मसीभाण्डं मसीकूपिका मेलण्डु मैलन्दुका इत्यादिभिः बहुभिः नामैः नामभिः आकार्यन्ते सामान्यतः तालपत्रेषु लेखनार्थं कृष्णवर्णामसी उपयुक्ता भवति मसी द्विविधा भवति या मसी जलसम्पर्के जाते अपगच्छति तादृशी मसी आङ्ग्ल्यां डेलिबल् इति जलसम्पर्के जातेपि मार्जयितुं यत्ने कृतेपि मसी नापगच्छति तादृशी मसी इण्डेलिबल् इति तालपत्रकोशाः आयुषि प्रतिक अतिक्रान्ते सति पुनः स्पष्टतायै पूर्वोक्तं लेमन्ग्रास् आयिल् इत्युच्यमानं तैलं लेपितं सत् अक्षराणि स्पष्टानि दृष्टिगोचराणि भवन्ति क्रिमिकीटादयश्च नष्टाः भवन्ति तालपत्रकोशानां रक्षणम् अस्य च रक्षणशब्दस्य अनेके पर्यायशब्दाः संस्कृते वर्तन्ते इत्ययं विषये एव संस्कृतभाषायाः प्रभुत्वं द्योतयति रक्षा परिरक्षणम् अभिरक्षा संरक्षा गुप्तिः त्राणं परित्राणं पालनं प्रतिपालनं गोपनम् अवनं पोषणम् इत्यादयः पर्यायाः रक्षणसामर्थ्यं यस्य स्यात् सः तालपत्रकोशानां सङ्ग्रहं कुर्यात् यतोहि तालपत्रकोशः शिशुना समः मृदुना हस्तेन शनैः वेगं विना सः स्प्रष्टव्यः एकैकस्यापि पत्रस्य परिवर्तनसमये जागरूकता अत्यावश्यकी जागरूकतायां नष्टायां पत्राणि भग्नानि भवेयुः अतः यथा वा पत्राणि न भग्नानि भवेयुः तथा शनैः जागरूकतया तालपत्रकोशः उद्घाटयितव्यः वयं चिन्तयामः यत् मनुष्याः सर्वेपि जातशत्रवः इति न केवलं मनुष्याणां शत्रुवो भवन्ति मूषकस्य बिडालोऽस्ति बिडालस्य तु कुक्कुरः कुक्कुरस्य च शार्दूलः इत्यादिरीत्या मृगाणामपि रिपवो भवन्ति एवमेव तालपत्राणाम् अनेके भवन्ति रिपवः ते च इत्थं क्रिमिकीटादयो अश्नन्ति चन्दनान् छदनान्यक्षराणि च इति रीत्या पत्राणि
पत्रस्थान्यक्षराणि च क्रिमिकीटादयः अश्नन्ति जलसम्पर्के जाते तालपत्रं नाशमुपैति अग्निसम्पर्के जाते सुतरां नष्टं भवति मूर्खाणां हस्ते तालपत्र लब्धस्तालपत्रकोशः नाशं ऋच्छति ते मूर्खाः तस्य महिमानं न जानन्ति यत्र कुत्रापि जले वा अग्नौ वा पातयन्ति एवमेव तालपत्रकोशबन्धः यदि श्लतो भवति तर्हि क्षतिर्भवति चत्रकगुणविशिष्टः यस्तावद् आङ्ग्लभाषायां फङ्गस् इति कथ्यते तेन आक्रान्ते सति अथवा तस्मिन् आक्रान्ते सति तालपत्रकोशोऽपि क्षतिं याति रक्तवर्णाः क्रमयः तालपत्रकोशभक्षणे अत् चतुराः अतः अस्मत्पूर्वजैः रजतवर्णाः क्रमयः तालपत्रकोशभक्षणे अतिचतुराः अतः अस्मत्पूर्वजैः अनुगृहीतम् अस्माकं वित्तजातं हस्तलिखिततालपत्रकोशं सर्वविधवैरिभ्यः रक्षणम् अस्माकं परमाय धर्माय भवति सहैव तालपत्रकोशस्य उपयोगवेलायामपि यथा तस्य ईषदपि बाधा न जायेत तथा स्प्रष्टव्यं पाठभेदाः ग्रन्थस्य अथवा पुस्तकस्य मुख्यं स्थानम् आवहति प्रायः कवीनां सृष्टौ तैः उपयुज्यमानं पदं युक्ततमं भवेत् तस्य पदस्य स्थाने अन्यत् पदं तथा युक्तं न भाति यथा कविना प्रयुक्तं परन्तु बहुषु साहित्यग्रन्थेषु शास्त्रग्रन्थेषु च पाठभेदाः भवन्ति केन कारणेन पाठभेदाः भवन्ति इति कृते परामर्शे प्रतिलेखकाः एव प्रतिलेखकानां बुद्धौ दृष्टौ वा तालपत्रकोशे वर्तमानः शब्दः प्रकारान्तरेण भाति तदनुसारं प्रतिलेखनं करोति प्रतिलेखनेन यल्लिख्यते तदेव पुस्तकम् अधिरोहति साधारणतः कुमारसम्भवे आदावेव पूर्वापरौ तोयनिधि विगाह्य इत्येकः पाठः तोयनिधि वगाह्य इत्यपरः पाठः द्वितीयस्तु पाठः बागुरेः आचार्यस्य अलोपं सूचयति पाठोऽपि साधुर्भवति एवमेव सर्वानपि पाठान्तरान् युक्ततरपाठत्वेन स्वीकर्तुं न शक्येत विनोदार्थं कश्चन विषयः प्रस्तूयते यत् अष्टाविंशतिशैवागमाः भवन्ति तेषु सुप्रभेदः अन्यतमः कश्चित् प्रतिलेखकः यश्च नूतनपण्डितः अनुभवहीनः किं कृतवान् सः सुप्रभेदशब्दं दुष्टं स्मृतवान् सः सुप्रभातशब्दं जानाति अतः सुप्रभातागमः इति परिष्कृतवान् इति एवमेव ताम्बूलं च समर्पयेदित्यत्र ताम्बालं च समर्पयेदिति तथापि युक्ताः समीचीनाः पाठभेदाः बहुभिः प्रकारैः भवन्त्येव यथा मुरलामारुतोद्धूतमगमत्कैतकम्रजः इत्यस्य स्थाने पाठान्तरत्वेन मुरचीमारुतोद्धूतमगमत्कैतकम्रजः दृश्यते उभावपि पाठौ साधू एव उभे अपि केरलदेशनदीवाचिके अतः नहानिः एवमेव कपालिन् इत्यस्य स्थाने पिनाकिन् इति तथा च हस्तलिखिततालपत्रकोशं दृष्ट्वा यः प्रतिलेखकः लिखति स यदि ज्ञानवान् लब्धानुभवः प्रकरणज्ञानवांश्च भवति सः समीचीनं योग्यं ग्रन्थं पुस्तकद्वारा सामाजिकेभ्यः दातुं प्रभवेत् पुस्तकप्रकाशनम् अद्य वयं तादृशीं पुस्तकप्रकाशनपर्यन्तां स्थितिं लब्धवन्तः इति सन्तोष्टव्यो विषयो भवति पुस्तकसम्पादनं नाम न साधारणं कार्यं सर्वविधसामग्री उपलब्धौ धनसत्त्वे तीव्रे उद्यमे सत्येव पुस्तकप्रकाशनं सुशकं पूर्वं तावत् सर्वोऽपि विषयजातः मुद्रणालये एव जातः ग्रन्थाः पुस्तकानि पत्रिकाः इति काश्चिद्वा भवन्तु तासां मुद्रणालया एव शरणम् अद्यत्वे कम्प्यूटर् इण्टर्नेट् इत्यादीनाम् आगमानन्तरं तद्वारा एव सर्वाणि कार्याणि प्रचलन्ति पुरा मुद्रणालये पुस्तकानि मुद्रणाय दातव्यानि चेत् मुद्राप्यमाणो विषयः स्वच्छपत्रेषु स्पष्टतरैः अक्षरैः लिखित्वा देया आसीत् तर्हि एव मुद्रणालयकार्यकर्तारः दत्तं विषयं सम्यक् मुद्रापयितुं क्षमन्ते स्म यतोहि ते अक्षरं केवलं जानीयुः व्याकरणादिषु तेषां ज्ञानं न स्यात् अतः यथा तेषां सन्देहो न जायेत तथा स्पष्टं विलिख्य देयं प्रथमवारं भागशः विषयान् मुद्राप्य परिष्करणार्थं शोधकस्य कृते प्रेषयेयुः शोधकोऽपि सम्यक् पठित्वा तत्रत्यान् दोषान् सङ्केतैः परिष्कारार्थं निर्दिशेत्
एवं द्विवारं वा त्रिवारं वा मुद्रणालयात् पुस्तकलेखन लेखककृते अथवा परिष्कर्तृकृते प्रेषयेयुः। यदा पुस्तकस्थः सर्वोपि विषयः निर्दुष्टो भवति तर्हि पुस्तकत्वेन मुद्रापयितुम् आदेशो दीयेत। निर्दुष्टपुस्तकत्वेन परिणामानन्तरं यथा यथा येन येन प्रकारेण स ग्रन्थः शोभायितः अलङ्कारितश्च भवेत् तथा बन्धनादिकं च कृत्वा प्रकाशनार्हं कुर्यात्। किञ्च अद्यत्वे नूतनतया मुद्रितानां ग्रन्थानाम् अथवा पुस्तकानां स्तरनिर्णयाय सङ्घाः समितयः वा भवन्ति। तादृशेषु सङ्घेषु यङ्कञ्चन सङ्घं शरणीकृत्य श्लाघापत्रे प्राप्ते सति पुस्तकम् अथवा प्रकाश्यमानो ग्रन्थो योग्यो भवति। तदनन्तरं पुस्तकविक्रयणादिकम् अत्यन्तं सुलभं। पुस्तकसम्पादनवृत्तिमतां तु प्रशस्तिः स्वाभाविकी भवति। पूर्वं बहूनां पुस्तकानां प्रकाशितत्वात् पश्चात्तनानि पुस्तकानि स्वत एव प्रसिद्धिं गच्छन्ति। संस्कृतपुस्तकानां बहूनां प्रकाशयितारः निर्णयसागराख्यः जीवानन्दविद्यासागरः चौकम्बा इति बह्व्यः संस्थाः पुस्तकानि प्रकाशयन्ति। यद्यपि निर्णयसागरपुस्तकप्रकाशनसंस्था अद्य नास्ति, तथापि तत्काले तत् संस्थायाः प्रमुखं स्थानम् आसीत्। स्वच्छत्वकारणेन विदुषां विश्वासः आदरश्च तस्य आसीत्। उपसंहारः। अस्माकं शीर्षकं तु मेनस्क्रिप्टालजी इति। मेनस्क्रिप्टालजी एतदेकं पदं बहून् अर्थान् लाति। ते च काचिन् मातृका तत्सम्बद्धा अन्या मातृकाः मातृकायाः लेखनम् अन्यतालपत्रकोशैस्सह तोलनं पाठभेदानां निर्देशनं मुद्रणालयाय पृथक्तया लेखनं मुद्रितविषयाणां सकृद्वा द्विस्त्रिर्वा शोधनम् एतत् सर्वं मेनस्क्रिप्टालजी इत्येकस्मिन् शीर्षके अन्तर्भवति। तालपत्रचयनसामर्थ्यं लिपिज्ञानं भाषाज्ञानं शास्त्रज्ञानम् अनुभवज्ञानं सर्वम् एकस्मिन् सङ्गीभूय तिष्ठत् सत् सम्पादकं पुस्तकप्रकाशपर्यन्तम् आनीय सफलयति। अतः मेनस्क्रिप्टालजी इत्येतत् विशालक्रीडाङ्गणवत् प्रशस्तं क्षेत्रं भवति। मेनस्क्रिप्ट् हस्तलिखिततालपत्रकोशः। मेनस्क्रिप्ट् इत्युक्ते हस्तलिखिततालपत्रकोशः। मेनस्क्रिप्टालजी इत्येतत् तत्सम्बद्धाः अनेके विषयाः। एतेषु सर्वेषु यः निष्णातो भवति तेन लभ्यमानं फलं लभ्यमाना प्रशस्तिः कीर्तिर्वा विशिष्टा भवति। अतः हस्तिमे हस्तिशैलाग्रे वस्तु पैतामहं धनम् इतिवत् श्रीमहानिगमान्तमहादेशिकाचार्यैः उक्तप्रकारेण अस्माकं भारते यावन्तः हस्तलिखिततालपत्रकोशाः सन्ति तावन्तः सर्वेपि अस्मत् पैतामहधनसमा एव। भाग्यायत्तानि तानि तद्वद्भ्यः दत्तवद्भ्यः अस्मत्पूर्वजेभ्यः धन्यवादान् समर्प्य उपसंवरामः।